శ్రీ గురుభ్యో నమః. హరి ఓం గణానాం త్వా గణపతిగుం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పతః శృణ్వన్నోతిభిశ్రీదసాదనం ప్రణో దేవీ సరస్వతీ వాజేభిర్వాజినీవతి ధీనామభిత్రయవతు. గణేశాయ నమః, సరస్వత్యై నమః. శ్రీ గురుభ్యో నమః. హరి భద్రం కర్ణేభిః శృణుయామ దేవాః, భద్రం పశ్యేమాక్షభిర్యజత్రాః. స్థిరైరంగైః స్తుష్టువాగుంసస్తనూభిः వ్యశేమ దేవహితం యదాయుః. స్వస్తి న ఇంద్రో వృద్ధశ్రవాः, స్వస్తి నః పూషా విశ్వవేదాः, స్వస్తి నస్తార్క్ష్యో అరిష్టనేమిः, స్వస్తి నో బృహస్పతిర్దదాతు. ఓం శాంతి శాంతి శాంతి. నమస్తే గణపతయే, త్వమేవ ప్రత్యక్షం తత్వమసి, త్వమేవ కేవలం కర్తాసి, త్వమేవ కేవలం ధర్తాసి, త్వమేవ కేవలం హర్తాసి, త్వమేవ సర్వం ఖల్విదం బ్రహ్మాసి, త్వం సాక్షాత్ ఆత్మాసి నిత్యం. ఋతం వచ్మి సత్యం వచ్మి, అవత్వం మాం అవవక్తారం అవశ్రోతారం అవధాతారం అవధాతారం అవానోచానమవశిష్యం అవపశ్చాతాత్ అవపురస్తాత్ అవోత్తరాతాత్ అవదక్షిణాతాత్ అవచోర్ధ్వాతాత్ అవాధరాతాత్. సర్వతో మాం పాహి పాహి సమంతాత్. త్వం వాङ्मयस्त्वं चिन्मयः, त्वमानन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयोऽभिज्ञानमयोऽसि. सर्वं जगदिदं त्वत्तो जायते, सर्वं जगदिदं त्वत्तस्तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति. त्वं भूमिरापो नलो निलो नभः, त्वं चत्वारि वा आग्पदानि, त्वं गुणत्रयातीतः, त्वं अवस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः. त्वां योगिनो ध्यायन्ति नित्यं. त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्सु परों. गणादीं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः परदरः अर्धेन्दुलसितं तारेण रिद्धम्. एतत्तव मनुस्वरूपम्. यकारः पूर्वरूपम्, अकारो मध्यमरूपम्, अनुस्वारश्च आन्त्यरूपम्, बिन्दुरुत्तररूपम्, नादः सन्धानम्, सगुंहिता सन्धिः. सैषा गणेशविद्या गणकऋषिः, निःसृद्गायत्री छन्दः गणपतिर्देवता. ओं गं गणपतये नमः. एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्. एकदन्तं चतुर्हस्तं पाशमण्कुशधारिणं रथं च वरदं हस्तेर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम्. आविर्भूतं सुसृष्ट्यादौ प्रकृते पुरुषात् परम्. एवं ध्यायति यो नित्यं सुयोगी योगिनां वरः. नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः. ॐ निधनपतये नमः. निधनपदान्तिकाय नमः. ऊर्ध्वाय नमः. ऊर्ध्वलिङ्गाय नमः. हिरण्याय नमः. हिरण्यलिङ्गाय नमः. स्वर्णाय नमः. स्वर्णलिङ्गाय नमः. दिव्याय नमः. दिव्यलिङ्गाय नमः. भवाय नमः. भवलिङ्गाय नमः. शर्वाय नमः.
सर्वलिंगाय नमः शिवाय नमः शिवलिंगाय नमः ज्वलाय नमः ज्वललिंगाय नमः आत्माय नमः आत्मलिंगाय नमः परमाय नमः परमलिंगाय नमः एतत्सोमस्य सूर्यस्य सर्वलिंगगुस्थापयति पाणिमन्त्रं पवित्रं सद्यो जातं प्रबध्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्वमान् भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतगमनाय नमो मनोन्मनाय नमः अघोरेभ्यो खगोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवों पुरुषस्य विद्मसहस्राक्षस्य महादेवस्य धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दिः प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ॐ ब्रह्म प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् वज्रनखाय विद्महे तीक्ष्णदग्धश्राय धीमहि तन्नो नारसिंहः प्रचोदयात् भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्य प्रचोदयात् वैश्वानराय विद्महे लालीलाय धीमहि तन्नो अग्नि प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यैश्च धीमहि तन्नो लक्ष्मी प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् साईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्वप्रचोदयात् साईरामाय विद्महे आत्मारामाय धीमहि तन्नो बाबा प्रचोदयात् आञ्जनेयाय विद्महे रामदूताय धीमहि तन्नो हनुमत् प्रचोदयात् मेधा देवी दुषमानानागात् विश्वासी भद्रा सुमनस्यमाना त्वया जुष्टानुदमाना धुरुक्तान् बृहत्पदेव भिदते सुवीराः त्वया जुष्टऋषिर्भवति देवि त्वया ब्रह्मा गतश्रीरुदत्वया त्वया जुष्टश्चित्रं विन्ददेव सुसानो जुषस्वत्रविनो न मेधे मेधां इन्द्रो दधातु मेधां देवी सरस्वती मेधां मे अश्विना बुभावा धत्तां पुष्करस्रजा अप्सरासु जया मेधा गन्धर्वेषु जगन्मनः देवी ऐं मेधा सरस्वती सामा आं मेधा सुरभिर्जुषता गुस्वाहा अमा आं मेधा सुरभिर्विश्वरूपा हिरण्यवर्णा जगती जगम्याम् ऊर्जस्वती पयसा पिन्वमाना सामा आं मेधा सुप्रतीकाजुषन्ताम् मयि मेधां मयि प्रजां मयि अग्निस्तेजो दधातु मयि मेधां मयि प्रजां मयि इन्द्र इन्द्रियं दधातु मयि मेधां मयि प्रजां मयि सूर्यो भ्राजो दधातु हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् जातवेदसे सुनवामसो ममनादि यतो निदहादिवेदः सरपरिसु दुर्गानि विश्वानावे वसन्तं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मबलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसे नमः अग्ने त्वं पारयानभ्यो अस्मान् शस्त्रुर्दुर्गानि विश्वा ऊर्ष्वभर्त्वेभुवनाभुर्विभवातोकायतनयायोः यक्ष्माणिनो दुर्गाः जातवेदर्शन् गन्धराभासृतादिवर्षिः अग्ने त्रिवर्मणदाग्नामोऽस्माकं बोधृतारुणाम् तन्राजितं समानमुखमग्निमुखे परमार्थदत्तात् ततः परशु दुर्गाणि विश्वाश्यामदेवो दुरिताध्यग्निः रत्नोषिणीढ्योद्वरेणाधोदानभ्यस्तदस्ये स्वाञ्चाग्नेर्धर्वं विप्रय स्वास्थ्यभ्यं सुसौभमायसस्व
गोभिर्जिष्णुभिजोनिषिक्तं तवेन्द्रविष्णोर्णसञ्चरेम आकस्विष्णुर्मसानो वैष्णवीं लोकैकमागेन्द्राम् आत्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात्। न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशुः परेण नाकं निहितं गुहायां विभ्राजते तस्य तयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्था सन्न्यासयोगाद्यतयस्तत्त्वाः हे ब्रह्मलोके सुपरान्तकाले परामृतात् परिमुच्यन्ते सर्वे दखलं विभावं परमेश्वरबोधं यत्पुण्डरीकं पुरमद्यतग्रस्तम् तत्रापि दघ्रं गगनं विशोकस्तस्मिन् यदन्तस्तदुपाधितव्यम् यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य परः स महेश्वरः। ॐ नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यमोदोधैषभे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदधे नमः यादेषु शिवतमा शिवं बभूव धेतनो शिवाचरव्यायातुहृदयानो रुद्रमलय यादे रुद्रशिवासनूरघोरा पापकाशिनी दयानस्तनुभासन्तमया गिरिशन्ताभिजागशी यामिशुङ्गिरिशन्तहस्ते विभर्जस्तवे शिवां गिरिधृगां ते पुरुषञ्जगते शिवेण वचसा गिरिसाक्षावदामसि यथा नः सर्वमिज्जगति यक्ष्मघुं सुमनासत् अद्य वोचदधिभक्ता प्रथमोदेव्यो विजये अहीकृत्य सर्वदाहाञ्जं भयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अनुनतो भ्रस्तु मङ्गलः ये क्षेमागुं रुद्रा अभितो दिक्षु श्रुता सहस्रसो वैशाखं हेणीमहे असौ यो वदर्पदिनीनग्रीवो विलोहितः उदयं गोपादुषन्नदुषन्नदहार्यः उदयं विश्वाभूतानि दृष्टो मृडयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अधो ये अस्य सत्त्वानोऽहं देभ्यो करन् नमः प्रमुञ्चतन्वनस्तमपयोराग्नियोर्जाश्च देहस्तैषवः पराथा भगवो मम अवदच्च धनुस्त्वगुं सहस्राक्षसदेशदे निशेनशल्याढामुखा शिवो नः सुमना भव विद्युन्दनर्गवर्धिनो विशल्यो बाणवागुम्भुता अनेशन्नस्येषमहापुरस्य निषङ्गति याते हेतुर्मे दुष्टमहस्ते बभूव हेतुर्भो तयास्मान् विश्वदस्वमयक्ष्मया परिभुजा नमस्ते अस्वाय सायानातदाय धृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव तन्वने हरिते तन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो ये दुस्तवारे अस्मन्निदेहितम् शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ॐ हर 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 ॐ नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्खाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवतराय च नमः तीर्थ्याय च गौर्याय च नमः भार्याय च भार्याय च नमः प्रतरणाय धोत्तर य च नमः आधार्याय च लाभ्याय च नमः षष्ट्याय च वेण्याय च नमः शिखत्याय च प्रवाह्याय च ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्
संच मे मयश्च मे भ्रियं च मे नुकामश्च मे कामश्च मे सोमरसश्च मे मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे श्रीमश्च मे धृतिश्च मे विष्णुं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे श्रेयं च मे मृतं च मे यक्ष्मं च मे नामयश्च मे जीवादुश्च मे दीर्घायुध्वं च मे मित्रं च मे भयं च मे सुगं च मे शयनं च मे सूषा च मे सुदिनं च मे सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रवान् स भूमिं विश्वतो भूत्वा अत्यतिष्ठद्दशाङ्गुलम् पौरुषये वेदगुं सर्वम् यद्भूतं यश्च भव्यम् उदामृतत्वस्यैशानः यदन्येनातिरोहति एतावानस्य महिमा अथोऽध्यायागुश्च पूरुषः आदोऽस्य विश्वाभूतानि त्रिबाधस्यामृतम् दिवि त्रिबाधोर्त्वमुदयेत् पुरुषः आदोऽस्येहाद्भवात् पुनः तथो विश्वम् वक्रावदे शासनारशने अभि अस्माद् विराड जायत विराजो अधिपूरुषः स जातो अत्यरिष्टद पश्चाद्भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमदन्वदः वसन्तोऽस्यासीराज्यम् ग्रीष्मयुत्मशरद्धभिः सप्तास्यासन् परिधयः सप्तक्षमिदकृताः देवायज्ञन्दन्वाराः अभद्रन् पुरुषम् पशुम् तम् यज्ञम् बर्हिषे प्रोक्षन् पुरुषम् जातमः कृतः तेर्देवायजन्त साध्यार्षयश्च ये अस्मादिज्ञात् सर्वौदः समृतम् बृहदाज्यम् अशोस्तागुश्चक्रे वायव्यान् आरण्यान् ग्राम्यांश्च ये अस्मादिज्ञात् सर्वौदः वृषः सामानि जग्धुरे छन्दागुंसि जग्धुरे तस्मात् यदुस्तस्मान् जायत तस्मादस्माजायन्त एकेशो भयादतः गावोह जग्धुरे तस्मात् अस्माज्जाता जावयः यत्पुरुषम् व्यदतुः कथिताभ्यकल्पयन् मुखम् यमस्य कौ बाहु कावूरुपादा उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरुदस्य यत्वैश्यः पद्भ्यागम् शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादीन्द्रस्याग्निश्च प्राणाद्वायुरजायत नाभ्यामासीदन्तरिक्षम् शीष्णौद्यौ समवर्तत अभ्याम् भूमिर्दशस्तोत्रात् तथा लोकागम् न कल्पयन् वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिभजन यदास्ते आदा पुरस्ताद्यमुदाजहार अक्रप्रविद्वान् प्रतिशस्त्रसृतः अवेवम् विद्वान् अमृतह्य भवति नान्यः पन्थायनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनागम् महिमानः स्पृशन्ते यत्र पूर्वे साध्या सन्ति देवाः ॐ नमो नारायणाय अभ्यसम्बोधप्रदव्यैरसाक्ष विश्वकर्मणः समवर्ततादि तस्य त्वष्टाभिदध्रूपमेधे तत्पुरुषस्य विश्वमादानमग्रे वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसः परस्तात् तमेवम् विद्वान्नमृतह्य भवति नान्यः पन्था विद्यते यदाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम्
महेश्चेनां मदमिच्छन्ति वेदसः यो देवेभ्यः सपदि यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुजाय ब्राह्मये ऋजं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे ह्रीश्चते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याक्तम् इष्टम् मनिषाणाम् अमुम् मनिषाणाम् सर्वम् मनिषाणाम् तच्छय्योरावृणीमहे गातुम् यज्ञाय गातुम् यज्ञपदये दैवीर्स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वम् जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ओम शांति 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 ओपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रभावापां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वापामायतनम् आयतनवान् भवति योऽग्नेरायतनं वेद आयतनवान् भवति आपो वाग्नेरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वापामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वापामायतनम् आयतनवान् भवति यश्चन्द्रमसायतनं वेद आयतनवान् भवति आपो वै चन्द्रमसायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वापामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वापामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वापामायतनम् आयतनवान् भवति यत्संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद योऽप्सुनाभं प्रतिष्ठितां वेद तदेव तिष्ठते राजाधिराजाय प्रसय्यसायिने नमो वयं वै श्रवणाय कुर्महे तमे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः। ॐ सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्ति। करपदभ्रष्टं मात्राहीनं यद्भवेत् तत्सर्वं क्षम्यतां देव नारायणि नमोऽस्तुते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्वता ईश्वरः।
अपराधसहस्राणि क्रियन्ते हर्निशं वयः दासो इति मामत्वा समस्मता ईश्वरः अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्षता ईश्वरः हरिः ओं दत्तश्रीता ईश्वरार्पणमस्तु श्रीगुरुभ्यो नमः हरिः ओं।
सनातन नित्य निरंजन भक्तपरायण नारायण निरंजन भक्तपरायण नारायण
नमो भगवते वासुदेवाय ओम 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 नमो भगवते चलो साई नाम गाते चलो गाते चलो साई नाम गाते चलो साई नाम गाते चलो साई नाम गाते चलो गाते चलो साई नाम गाते चलो माधव गोविंद
गोपाल जय जय गोविंद जय जय गोपाल जय जय राधा रमण हरि गोविंद जय जय कृष्ण की जय जय कन्हैया की जय जय मोर मुकुट बंसी वाले की जय जय मोर मुकुट बंसी वाले की जय जय गोविंद हरे मुरारी हे नाथ नारायण वासुदेव हरि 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 बोलो हरि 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 बोलो हरि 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 बोलो हरि हरि के गुण गाओ गोविंद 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 बोलो हरि गोविंद के गुण गाओ साई राम बोलो साई श्याम बोलो साई राम बोलो साई श्याम बोलो साई नाम गुण गाओ गोविंद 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 बोलो गोविंद के गुण गाओ हरि गोविंद के गुण गाओ हरि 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 बोलो हरि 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 बोलो हरि हरि के गुण गाओ गोविंद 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 बोलो गोविंद के गुण गाओ साई राम बोलो साई राम बोलो साई राम बोलो साई राम बोलो साई राम गुण गाओ गोविंद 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 बोलो गोविंद के गुण गाओ साई गोविंद के गुण गाओ हरि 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 बोलो कृष्ण राधा जय कृष्ण राधा कृष्ण राधा जय कृष्ण राधा कृष्ण राधा जय कृष्ण राधा बाल कृष्ण नवनीत चोरा बाल कृष्ण नवनीत चोरा बाल कृष्ण नवनीत चोरा
राधे गोविंद राधे गोपाल रघुनंदा आनंद नंद गोपाला आनंद नंद गोपाल राधे गोविंद राधे गोपाला राधे गोविंद राधे गोपाल आनंदानंद गोपाल साईं हमारा हम साईं के ऐसा प्रेम हमारा हमारा हम साईं के ऐसा प्रेम हमारा साईं हमारा हम साईं के ऐसा प्रेम हमारा साईं राम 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 हमारा सत्य साई है नाम तुम्हारा शिरडी साई अवतारा हिंदू मुस्लिम सिख ईसाई सबका पालनहारा साईं राम हमारा साईं राम हमारा साईं हमारा हम साईं के ऐसा प्रेम हमारा साईं राम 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 हमारा साईं है नाम तुम्हारा शिरडी साई अवतारा साईं है नाम तुम्हारा शिरडी साई अवतारा हिंदू मुस्लिम साई सबका पालनहारा साईं राम हमारा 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 साईं हमारा हम साईं के ऐसा प्रेम हमारा प्रभु रामचंद्र के गुरु का हनुमान
आंजनेया प्रभु रामचंद्र के दूता हनुमंता आंजनेया प्रभु रामचंद्र के दूता हनुमंता आंजनेया भीमा आंजनेया बल भीमा आंजनेया प्रभु रामचंद्र के दूता हनुमंता आंजनेया रामचंद्र के दूता हनुमंता आंजनेया